नमो नमः अहं अधुना किञ्चित् भक्तुकामः अस्मि न खलु वयः तेजसः हेतुः। अर्थात् वयः केवलं तेजसः हेतु इति न, तेजसः हेतु अपि अन्यं वस्तु भवति न तेजसः एकरूपता। तेजसः एकरूपता न भवति, तेजसः कारणरूपेण अन्यानि वस्तूनि समायान्ति। पराक्रमः कदाचित् सत्यं नीत्वा भवति, बुद्धिं नीत्वा भवति, निरन्तरतां नीत्वा भवति, बहूनि कारणानि वर्तन्ते। अतः केवलं वयः एव कारणं न, सत्यं एव कारणं न, अन्यानि कारणानि भवन्ति इति प्रसंगेण अहं कथयितुम् इच्छामि यत् बुद्धिः अपि पराक्रमस्य कारणस्वरूपं। यदि मनुष्यः बुद्धिहीनः भवति तदा सः किमपि कार्यं कर्तुं न शक्नोति। पराक्रमसमये, सङ्ग्रामसमये बुद्धेः आवश्यकता वर्तते। यदि कश्चित् बुद्धिहीनः वर्तते तदा सः कार्यं कर्तुं न शक्नोति, बुद्धेः आवश्यकता वर्तते। अतः मनुष्यः बुद्धिवैभवयुक्तः भवेयुः। यस्मिन् मनुष्ये बुद्धिः वर्तते, बुद्धिः वैभवसदृशा वर्तते। यदि कस्मिन् बुद्धिः वर्तते तदा सः वैभवशाली वर्तते। यः बुद्ध्या वैभवशाली वर्तते सः पराक्रमी वर्तते। अतः पराक्रमस्य विवर्धनार्थं बुद्धिः बहु आवश्यकी भवति। अतः बुद्धेः विवर्धनार्थं अस्माभिः चेष्टा करणीया। पुस्तकानि पठित्वा, गुरोः समीपे गत्वा, ज्येष्ठेभ्यः श्रेष्ठेभ्यः वरिष्ठेभ्यः गरिष्ठेभ्यः समीपे गत्वा अस्माभिः ज्ञानं ग्रहणीयं। यदि अस्माकं समीपे ज्ञानम् अस्ति तदा वयं बुद्धिमन्तः। बुद्धिमन्तः जनाः एव स्वकीयजीवनसङ्ग्रामे विजयं प्राप्नुवन्ति इति कथनस्य आशयः। यस्य बुद्धिः स जीवति। अतः बुद्धिवैभवस्य उन्नत्यर्थम् अस्माभिः चेष्टा करणीया। पुस्तकानि पठित्वा भवतु, बहु उपकरणानि पठित्वा भवतु, प्रयोगं कृत्वा भवतु, गरिष्ठेभ्यः वरिष्ठेभ्यः गुरुभ्यः ज्ञानं गृहीत्वा भवतु, समाचारपत्राणि पठित्वा भवतु, पुस्तकानि पठित्वा भवतु, यत्र कुत्रचित् भवतु, अस्माकं बुद्धिः वर्धनीया। बुद्धिः वैभवसदृशा अस्ति, बुद्ध्या एव विजयः प्राप्यते। अतः बुद्धिं परित्यज्य किमपि न प्राप्यते। बुद्धिः एव पराक्रमस्य कारणस्वरूपं। यत्र बुद्धिः तत्र पराक्रमः, यत्र पराक्रमः तत्र विजयः। नमो नमः, नमो नमः।